प्रिय वीक्षकाः संवादमालां प्रति भवद्भ्यः हार्दं स्वागतम्। दैनंदिन जीवने संस्कृतभाषायाः प्रयोगः अत्यंतं सुकरः। विभिन्नेषु प्रसंगेषु कथं तया भाषया व्यवहारः करणीयः इति अत्र दर्शितम् अस्ति। तादृशाः 17 प्रसंगाः अत्र स्वीकृताः सन्ति। प्रत्येकं प्रसंगमपि भवन्तः सावधानतया पश्यन्तु, तत्रत्यं संवादं शृण्वन्तु च। अनन्तरं तेनैव प्रकारेण भवन्तः अपि संस्कृतेन संवादं कुर्वन्तु। कुतो विलम्बः? शुभस्य शीघ्रं। भवतां भाषाभ्यासस्य आरम्भः इदानीमेव भवतु। भवतां प्रयत्नः सफलः भवतु। धन्यवादः। निद्रा बाधते अम्ब दश निमेषानन्तरम् उत्तिष्ठामि। अद्य विद्यालये परीक्षा अस्ति खलु, भवती न जानाति किम्? जानामि, किन्तु दश निमेषानेव निद्रामि भोः। किमपि करोतु, अहं तु न पुनः उत्थापयामि। भवती कदा उचितवती? पञ्चवादने। पञ्चवादने तदा एव किमर्थं मां न उत्थापितवती? तदा आरभ्य उत्थापयन्ती एव अस्मि, भवती न उत्तिष्ठति एव। महती निद्रा बाधते भोः, परीक्षा यदा सन्निहिता तदा एव मम निद्राधिका। तदहं जानामि, भवतु इदानीं समयं व्यर्थं न करोतु, शीघ्रं स्नानं कृत्वा किञ्चित् पठतु। भवतु, तथैव करोमि। शीघ्रं शीघ्रम्। अग्रजे, भवती किं करोति? जानामि, भवती रङ्गवल्लीं लिखति खलु? आम्, अहं रङ्गवल्लीं लिखामि। पितामह, भवान् किं करोति? अहं भ्रमणं करोमि। पितामहः भ्रमणं करोति। भवती किं करोति? अहं पुष्पं चिनोमि। भवती किं करोति? अहं किं करोमि? पितामहः भ्रमणं करोति। दाता, भवान् किं करोति? अहं पत्रिकां पठामि। ओहो, तातः पत्रिकां पठति। वत्स, अम्बा किं करोति पश्यतु। पश्यामि।
अहं जलसेचनं करोमि। तातः किं करोति? तातः पत्रिकां पठति। अग्रजः किं करोति इति पश्यतु। पश्य अहं गृहपाठं लिखामि। सामर्थ्यम् अल्पम् अस्ति, अतः कार्यवेगः अतीव न्यूनः। मम सङ्गणके अपि सा एव समस्या आसीत्, किन्तु गतमासे मम पिता सङ्गणकस्य सामर्थ्यं वर्धितवान्, अतः इदानीं तस्य वेगः अधिकः जातः अस्ति। अहमपि मम पितरं वदामि तथैव करोतु इति। भवती किम् अन्वेष्टुम् उद्युक्ता? संस्कृते विज्ञानविषयाः के सन्ति इति अन्वेषणीयम् आसीत्। ओ, तद्विषये प्रैड् आफ् इण्डिया इत्यत्र बहवः विषयाः उपलभ्यन्ते। एवं? भवती कथं जानाति? गतसप्ताहे अस्माकं महाविद्यालये विज्ञानकक्ष्यायां स एव चर्चाविषयः आसीत्। तदा अस्माकम् आचार्यः अन्तर्जाले तद्विषयकान् बहून् अंशान् प्राइड आफ् इण्डिया इत्यत्र दर्शितवान्, अतः जानामि। भवत्याः आचार्यः तादृशमपि साहाय्यं करोति किम्? अथ किम्, सः अस्मासु नितरां स्निह्यति। भवत्याः आचार्यः? सोपि अस्मासु स्निह्यति एव, परन्तु तस्य सङ्गणकस्य तावान् परिचयः नास्ति, अतः सः ग्रन्थालयं गत्वा पुस्तकानि पठित्वा विषयान् सङ्गृह्णातु इति वदति। मम तु ग्रन्थालये अन्वेषणापेक्षया अन्तर्जाले अन्वेषणं सुकरम् इति भाति। मम अपि स एव अभिप्रायः। भवतु, कथं प्रवर्तते भवत्याः वार्षिकपरीक्षायाः सज्जता? प्रवर्तते, चिन्ता नास्ति, भवती तु सम्यगेव करोति, अहं जानामि। तथा नास्ति भोः, ममापि सज्जता पर्याप्तमात्रेण न प्रवर्तते, परन्तु मासद्वयानन्तरं खलु परीक्षा, तावता सम्यक् पठिष्यावः। सत्यं, तथैव करिष्यावः। केशप्रसादनं करोतु। आगता। अहो, केशाः धूलिदूसरिताः सन्ति, श्वः शिरस्नानं कारयिष्यामि। भवतु, इदानीं शीघ्रं करोतु, विद्यालयस्य विलम्बः भवति। अद्य कः विशेषः विद्यालये? विशेषः कोऽपि नास्ति, किन्तु वार्षिकोत्सवः सन्निहितः खलु, अतः सांस्कृतिककार्यक्रमाणां सज्जताः प्रचलन्ति। भवती कस्मिन् कार्यक्रमे अस्ति? समूहनृत्ये। अन्याः काः तत्र भागं वहन्ति? मम सख्यः मेघना, शिल्पा, शीला, सन्ध्या च। अहो, भवत्यः एव पञ्चकन्यकाः वा? आम्। अम्ब, वेणीबन्धनं दृढं मा करोतु, वेदना भवति। यदि दृढं न करोमि शिथिलं भवति। चिन्ता मास्तु, अन्यथा वेदना भवति। भवतु, शिथिलतया एव वेणीबन्धनं करोमि। अत्रान्तरे भवत्याः परीक्षाः कदा भवन्ति? मार्च् मासे। तदर्थमपि सज्जता करणीया? अस्तु अम्ब, इदानीं तु सर्वे वार्षिकोत्सवस्य सज्जतायां स्मः, सः समाप्तः चेत् अनन्तरं तु पठनमेव। भवतु,
दर्पणं दृष्ट्वा जानातु केशप्रसादनं सम्यक् अभवत् न माहिति मम अम्बा करोति चेत् सम्यक् एव न कापि चिन्ता निपुणं भाषते भवतः गृहम् अतीव सुन्दरमस्ति धन्यवादः आगच्छतु उद्यानं दर्शयामि गायत्री भवती अपि आगच्छति वा आगच्छामि गच्छामि एषः आम्रवृक्षः एते वृक्षाः कदा आरोपिताः गतवर्षे अन्येपि बहुविधाः वृक्षाः सन्ति एषा मल्लिकालता खलु आम् एताः सर्वाः मल्लिकालताः तत्र पश्यतु बहूनि पुष्पाणि अपि सन्ति अहो सुन्दराणि सन्ति एतानि पनसफलानि न पक्वानि ओ जम्बीराणि तु पक्वानि सन्ति सत्यं आनेष्यामः तानि बहु बीजफलानि खलु आम् बीजपूरफलानि इत्यपि तेषां नाम तानि अतीव मधुराणि भवन्ति भवतां गृहं यथा तथा उद्यानमपि अतीव सुन्दरमस्ति धन्यवादः चिन्ता नास्ति अद्य आचार्यः इतोपि न आगतवान् आचार्यः यः कञ्चन लेखं पठन्तु इति आदिष्टवान् आसीत् खलु भवान् तं पठितवान् वा नैव किमर्थं सः ग्रन्थः न प्राप्तः ग्रन्थालयः स्यात् ग्रन्थालयमपि विचारितं ततः अश्विनी नीतवती अस्ति अश्विनी वा सः अत्रैव अस्ति खलु पृच्छामः अश्विनी भो अश्विनी किं विज्ञान इतिहासपुस्तकं ग्रन्थालयात् भवत्या स्वीकृतं खलु आम् पठनं समाप्तं नैव ह्यः एव स्वीकृतं मया द्वित्रदिनाभ्यन्तरे पठिष्यामि तत्रत्यः एकः लेखः शीघ्रं पठनीयः अस्ति कृपया तत् पुस्तकं ददाति वा मयापि पठनीयं भोः ग्रन्थालये तस्य अन्या प्रतिकृतिः नास्ति आचार्यः तु अद्यैव पठनीयम् इति उक्तवान् अस्ति तर्हि एवं करोतु इदानीं पुस्तकं ददामि अद्यैव तम् एकं लेखं पठित्वा श्वः प्रत्यर्पयतु तथैव भवति अहं कथं पठामि चिन्तां न करोतु अहं तस्य लेखस्य छायाप्रतिकृतिं कारयामि सः उत्तमः उपायः स्वीकरोतु पुस्तकं धन्यवादः श्वः प्रत्यर्पयितुं न विस्मरतु नैव अवश्यं प्रत्यर्पयिष्यामि क्षम्यतां वदतु अत्र रवीन्द्रनाथस्य गृहं कुत्र अस्ति कः रवीन्द्रनाथः सः वित्तकोषे कार्यं करोति उन्नतः अस्ति न स्मरामि खलु तस्य पत्रसङ्केतः अस्ति किं पत्रसङ्केतः एवमस्ति गृहसङ्ख्या 14 तृतीयः उपमार्गः गान्धीनगरम् अहो एषः द्वितीयः उपमार्गः अस्ति तृतीयः उपमार्गः एतस्य
समानांतर मार्गः अस्ति। एवं वा, परन्तु तत्र फलकं न आसीत्। तत्तु सत्यमेव। भवान् मित्रस्य नाम किम् इति उक्तवान्? रवीन्द्रनाथ इति खलु? आम्। सः गृहस्य अभिज्ञानं किमपि उक्तवान् वा? अहो, इदानीं स्मृतवान्। तेन उक्तमासीत् यत् तस्य गृहस्य पुरतः कश्चन चम्पकवृक्षः अस्ति इति। तस्मिन् मार्गे सः एकः एव चम्पकवृक्षः अस्ति इत्यपि तेन उक्तम् आसीत्। ज्ञातं ज्ञातम्, इदानीं ज्ञातं। तत् गृहम् इतः समीपे एव अस्ति। प्रतिदिनं प्रातः यदा अहं भ्रमणाय गच्छामि तदा तस्य चम्पकवृक्षस्य पुष्पाणां सुगन्धं जिघ्रमेव गच्छामि, अतः सम्यकेव जानामि। तत्र कथं गन्तव्यम्? एतस्य मार्गस्य अन्तपर्यन्तं गच्छतु, ततः दक्षिणतः पुनरपि प्रथमं दक्षिणतः गच्छतु। तत्र वामतः चतुर्थगृहमेव तत्। किम् अहम् आगत्य दर्शयामि वा? न आवश्यकम्। भवान् स्पष्टतया उक्तवान् खलु, अहं स्वयमेव गन्तुं शक्नोमि। धन्यवादः। स्वागतम्। भगिनी आगच्छतु। किं कुर्वती अस्ति भवती? अहं पाकार्थं शाकानि कर्तयन्ती अस्मि। ओ एवं वा, अस्तु भवती अनुवर्तयतु, अहम् अत्रैव उपविशामि। तिष्ठतु, कटं ददामि। मास्तु भोः, अहम् एवमेव उपविशामि, एवमेव सम्भाषणं कुर्मः। तथैव भवतु। किं भोः, शाकापणमेव गृहम् आनीतवती अस्ति, कः विशेषः? अद्य मम अनुजः भोजनार्थम् आगच्छति, तस्य पत्नी अपि आगमिष्यति। नवोढौ खलु? ओ एवं वा, तर्हि विशेषपाकः करणीयः भवति। किं किं करोति? आलुकानि सन्ति खलु, आलुकैः क्वथितं करोमि। एषः कूष्माण्डः किल, कूष्माण्डेन किं करोति? कूष्माण्डेन तेमनं करोमि। भिण्डीनकैः व्यञ्जनं करोमि इति चिन्तयामि। अनन्तरम् एतत् उर्वारुकं किल, उर्वारुकेन किं करोति? उर्वारुकेण ताक्रं व्यञ्जनं तेमनं सर्वं कर्तुं शक्यते। अद्य तु अहं तेन ताक्रं करोमि। भवती सर्वं कर्तुं शक्नोति, मिष्टान्नं किमपि करोति? आम्, तत्तु करणीयमेव खलु। गोधूमचूर्णेन लड्डुकं करोमि इति चिन्तयामि, किन्तु तत् सम्यक् भवेत् वा न वा इति संशयः। तर्हि गृञ्जनकम् अस्ति खलु, गृञ्जनकेन हल्वा खाद्यं करोतु। तथैव करिष्यामि। पायसं किमपि? चणकेन गोधूमेन मुद्गेन वा पायसं कर्तुं शक्यते एव, किन्तु मम अनुजः तद् न इच्छति, अतः न करोमि। रोटिकां करोति खलु? आम्, रोटिका करणीया एव, रोटिकया सह शाकमपि करणीयम्। वृन्ताकः अस्ति खलु, वृन्ताकेन शाकं करोतु। सत्यं, तथैव करिष्यामि। भवत्याः गृहे कः पाकः भोः? मम गृहे किम्, सामान्यपाकः। सत्यं भोः, सर्वेषु गृहेषु प्रतिदिनं सामान्यपाकः एव। यदा अतिथयः आगमिष्यन्ति तदा तु विशेषपाकः करणीयः भवति। अद्य मम गृहे कारवेलेन व्यञ्जनं कृतवती, कारः तु अस्ति एव। वदतु, अन्यः कः विशेषः? विशेषः कोऽपि नास्ति, अहं साधयामि। किमर्थं भोः, भोजनं कृत्वा एव गच्छतु। नैव, इदानीं गन्तव्यम्,
पुनः आगमिष्यामि। सत्यं ममापि बहूनि कार्याणि सन्ति। अनुजः अपि इदानीम् आगच्छेत् शीघ्रं कार्याणि समापनीयानि। हरिओम हरिओम अहम जनगणना कार्यार्थम आगता अस्मि। एवं अस्मिन् गृहे कति जनाः निवसन्ति? चत्वारः। भवान? अहम् अस्मि गोविन्दः। भवान् एव गृहस्वामी? आम्। भवतः पूर्णं नाम? गोविन्दनायकः। वयः? वयः 43 वर्षाणि। गृहे अन्ये के निवसन्ति? मम पत्नी द्वौ पुत्रौ च। पत्न्याः नाम किं? रत्नमाला। तस्याः वयः? 35 वर्षाणि। पुत्रयोः नामनि? प्रथमः अतुलनायकः, तस्य 14 वर्षाणि। द्वितीयः अनिलनायकः, तस्य 10 वर्षाणि। साधु, भवतां मातृभाषा? संस्कृतम्। एवं गृहे संस्कृतेन एव वार्तालापं कुर्वन्ति भवन्तः? आम्। बहिः? बहिः कदाचित् संस्कृतेन वदामः, कदाचित् स्थानीयभाषया अपि वार्तालापं कुर्मः। भवान् किं कार्यं करोति? अहं सर्वकारीयसेवायाम् अस्मि। कस्मिन् विभागे? सार्वजनिकशिक्षणविभागे। पत्नी? सा विद्यालये शिक्षिका अस्ति। साधु, भवतः दूरभाषाक्रमाङ्कः? 9 4 4 9 0 3 6 2 7 7। धन्यवादः। स्वागतम्। जनगणना तु सम्यगेव, यदा कदापि आगच्छन्ति। जानाति वा भवती? ओ, तत्र किमस्ति, अतीव सरलं। कदाचित् मामपि शिक्षयतु भोः। अवश्यं, वस्तुतः तत्र शिक्षणीयं किमपि नास्ति, उपवेष्टव्यं, धैर्येण चालनीयं, तावदेव। कष्टं चेत् अपि पठनीयमेव खलु।
भोः संस्कृतनिबन्धः कदा दातव्यः अस्ति? पञ्चदशदिनाङ्कात् पूर्वम्। ओहो, अद्य त्रयोदशदिनाङ्कः, तन्नाम परश्वः एव अन्तिमदिनाङ्कः। मया लेखनमेव न आरब्धं भोः। भवत्या लेखनम् आरब्धं वा? आरम्भः कृतः, परन्तु अग्रे किं लेखनीयम् इत्येव न स्फुरति। पाठ्यपुस्तके एव केचन अंशाः सन्ति, तानपि योजयित्वा किञ्चित् लिखित्वा समापयतु। तथैव करणीयं भवति। भवती अद्यैव लिखतु, श्वः मह्यं ददातु, अहं दृष्ट्वा लिखामि। अहं तथा न करणीयं, स्वबुद्ध्या लेखनीयम्। सत्यं, किन्तु यस्याः बुद्धिः एव नास्ति तया किं करणीयं भोः? किं भवत्याः बुद्धिः नास्ति वा? का वा विश्वसिति तत्र? भोः आचार्य आगतवान्। अस्तु, अहं परश्वः मेलिष्यामि। धन्यवादः। भवतः नाम किम्? मम नाम महेशः। किं शिक्षणं प्राप्तं भवता? स्नातकोत्तरपदवी प्राप्ता अस्ति। पाठनानुभवः कोऽपि अस्ति? आम्, वर्षं यावत् चिन्मयविद्यालये पाठितवान्। एवं, तत्र किमर्थम् उद्योगं त्यक्तवान् भवान्? अहं श्रुतवान् यत् भवतां विद्यालये इतोपि उत्तमः अवसरः अस्ति इति, अतः अत्र आगन्तुम् इष्टवान्। किं भवान् शिक्षकप्रशिक्षणं प्राप्तवान्? आम्, वर्षद्वयात् पूर्वमेव प्राप्तवान्। कक्षायां पाठनावसरे छात्राः यदि भवतः पाठनं न शृण्वन्ति तर्हि किं करोति भवान्? इतोपि आकर्षकतया पाठयितुं प्रयत्नं करोमि, येन ते अवश्यं शृणुयुः। शोभनम्, अनेन उत्तरेण अतीव सन्तुष्टोऽस्मि। धन्यवादः। अन्येषु केषु विषयेषु भवतः आसक्तिः अस्ति? पठने लेखने च महती आसक्तिः मम। किं किं लिखति भवान्? पद्यं, लेखं, वार्तां चापि लेखितुं शक्नोमि। समीचीनम्। अवकाशदिने किं करोति भवान्? कदाचित् ग्रामं गच्छामि, अन्यथा अग्रिमपाठस्य सज्जतां करोमि। उत्तमम्, इदानीं गन्तुम् अर्हति भवान्। सप्ताभ्यन्तरे वयं पत्रं प्रेषयिष्यामः। धन्यवादः। स्वागतम्। नमस्ते। पत्रकारगोष्ठीं प्रति सर्वेषां स्वागतम्। आरम्भे सर्वे स्वपरिचयं वदन्तु। मम नाम अनिता, अहं लोकवार्तायाः प्रतिनिधिः। मम नाम गोविन्दभट्टः, अहं नवप्रभातस्य प्रतिनिधिः। मम नाम शारदा, अहं सम्भाषणसन्देशस्य उपसम्पादिका। मम नाम सुचित्रा, अहं दिनप्रभायाः उपसम्पादिका। मम नाम मोहनकुमारः, अहं दैनिकजागरणस्य प्रतिनिधिः। मम नाम अश्वत्थामः, अहं प्रजावाण्याः प्रतिनिधिः। उत्तमम्, इदानीम् आरम्भं कुर्मः। Thank you.
किम् अभवत्? न ज्ञायते भोः। अहमेव प्रयत्नं करोमि। हा करोतु। यन्त्रे कोऽपि दोषः स्यात्? स्यात्, भवतु, अहमेव प्रयत्नं करोमि। कार्बोरेटर् स्वच्छं नास्ति वा इति? स्वच्छमस्ति भोः, परह्य एव तत् स्वच्छीकारितमस्ति। तर्हि किमर्थम् एवं भवति? अहं न जानामि। कुत्र गन्तव्यं भवता? अशोकनगरम्। ओहो, तत्तु बहु दूरे अस्ति। अत्र समीपे कुत्रापि यानसमीकर्ता अस्ति किम्? यथा अहं स्मरामि, समीपे कोऽपि नास्ति। किलोमीटर् द्वयं गन्तव्यं तु भवति। तर्हि किं करणीयम् इदानीं? यानं तावद्दूरं नोदनीयं खलु? अथवा एवं करोतु, यानम् अत्रैव भवतु, भवान् तत्र गत्वा तम् आनयतु, यानं समीकार्य नयतु। यानम् अत्र त्यक्त्वा गच्छामि चेत् चिन्ता नास्ति किम्? न कापि चिन्ता, कोऽपि किमपि न करोति। तर्हि तथैव करिष्यामि। मम कश्चन संशयः। कः संशयः? याने इन्धनतैलम् अस्ति खलु? परिशीलयामि। अहो, सत्यमेव खलु, इन्धनतैलमेव नास्ति। तर्हि समस्या परिहृता। किन्तु कथं गच्छति भवान्? एवं करोमि, अत्रैव इन्धनतैलम् आनयतु इति मम मित्रं दूरवाण्या सूचयामि, सः आनयति। तथैव करोतु। धन्यवादः। स्वागतम्। पाककार्ये सहायं करवाणि? नावश्यकं नयने, अद्य अहमेव करोमि, अग्रे तु भवत्या करणीयम् एव खलु। अद्य कः पाकः? सूपः, क्वथितं, व्यञ्जनं च, ओदनं तु भवती एव। रोटिका करणीया नास्ति वा? रोटिका अपि करणीया, मम पतिः रोटिकामेव इच्छति। भवती? अहं तु यदस्ति तत् खादामि, अस्ति चेत् रोटिकां खादामि, नो चेत् ओदनं खादामि। भवत्याः पतिः न तथा, तस्य प्रतिदिनमपि ओदनं भवेदेव। चिन्ता मास्तु, भवती किं खादति, ओदनं रोटिकां वा? मम द्वयोरपि अभ्यासः अस्ति। उत्तमं, भवती पाकं कर्तुं जानाति किम्? आम्, अधिकं पाकं न जानामि, सामान्यपाकं जानामि। तावत् पर्याप्तम्। अद्य व्यञ्जनं केन शाकेन क्रियते? आलुकेन। अहम् आलुकं कर्तयामि किम्? अस्तु, आलुकं तत्र अस्ति, कर्तयतु। खण्डद्वयं, खण्डत्रयं वा करोतु, पर्याप्तम्, अनन्तरं पक्वं कुर्मः। कर्तितानि स्वीकरोतु। तण्डुलं, तुवरिधान्यम्, आलुकं च युगपदेव पचामः, तेन शीघ्रं पाकः भवति। सत्यं, मम अम्बा अपि तथैव करोति। एवं सः महात्मा देशस्य निमित्तं बहुविधानि कष्टानि सोढ्वा अन्ते प्राणार्पणं कृतवान्। प्रियच्छात्राः, अस्य तात्पर्यं तु एवमस्ति, यदि युवानः सङ्कल्पं करिष्यन्ति ते किमपि कर्तुं प्रभवन्ति। भवादृशाः छात्राः, युवानः यदि प्रेरिताः भविष्यन्ति तर्हि तैः साधयितुम् अयोग्यं किमपि नास्ति। वयं सर्वे मिलित्वा
युवानः यत्किञ्चित् कर्तुं प्रभवामः। भवतु, अद्यतन पाठः अत्रैव समाप्तः भविष्यति। अग्रिमकक्षायां पुनः मेलिष्यामः। अद्यतनः पाठः समीचीनः आसीत् भोः। आम्, आचार्यमहोदयस्यापि अद्य पाठने महान् उत्साहः आसीत्। अयं तु तस्य प्रियः विषयः, अतः तावान् उत्साहः। अन्यथा? अन्यथा किम्? अन्यथा पूर्वतनकालांश इव एषः अपि नीरसः भवेत्। अहो, सा महोदय अद्य श्रान्ता आसीत्, अतः कथमपि पाठं समापितवती तावदेव। भवान् तदा निद्रामेव कृतवान्? निद्रां न कृतवान् भोः, नेत्रनिमीलनं कृतवान् आसम्, तावदेव। भोः, परीक्षायाः समयसारिणी घोषिता अस्ति। एवम्? आम्, सूचनाफलके सर्वं विवरणं स्थापितमस्ति। कदा? प्रातः एव स्थापितमस्ति। एवं वा, मयापि न दृष्टं भोः। भोजनविरामसमये गत्वा पश्यावः। सत्यं, तथैव कुर्वः। सूचनाफलके अन्यापि सूचना अस्ति, तामपि पठतु। का सा सूचना? कथमपि गच्छति किल, पठित्वा भवान् एव जानातु। अस्तु भोः, अहमेव पठित्वा जानामि, धन्यवादः। एषः संस्कृतभारत्याः कार्यालयः। आम्, आगच्छतु, स्वागतम्, उपविशतु। धन्यवादः। वदतु, भवतः किं साहाय्यं करोमि? अहं पुस्तकानि क्रेतुमिच्छामि। एवं? दर्शयामि। अस्तु। संस्कृतचित्रपदकोशः, एषः आङ्ग्लसंस्कृतकोशः, एषः हिन्दीसंस्कृतकोशः। संस्कृतचित्रपदकोशं हिन्दीसंस्कृतशब्दकोशं च ददातु। उत्तमम्, अन्यत् किं ददामि? अन्यानि पुस्तकानि दर्शयतु। एषः संस्कृतभाषाप्रवेशः, एषः सुगन्धः कथानां सङ्ग्रहः, एषः परिष्कारः लेखानां सङ्ग्रहः। अहं भाषाप्रवेशम् अधुना क्रेष्यामि, सुगन्धं परिष्कारञ्च अग्रे क्रेष्यामि। तथैव भवतु। व्याकरणपुस्तकानि सन्ति किम्? आम्, सन्ति, तानि अपि दर्शयामि। हरिणाक्षि, एषः सन्धिः, एषः समासः, एतत् कारकं च। किम् एतानि पठित्वा व्याकरणम् अवगन्तुं शक्नोमि? निश्चयेन, उत्तमानि पुस्तकानि एतानि। एतानि कः लिखितवान्? विख्यातः वैयाकरणः महाबलेश्वरभट्टः लिखितवान्। अहं समासं सन्धिं च अद्य नयामि, तारकम् अग्रे नेष्यामि। तथैव भवतु। अन्यानि पुस्तकानि दर्शयतु भोः। एषा व्यवहारसाहस्री, एषा कौशलबोधिनी, एषा कालबोधिनी, एषा ललितबोधिनी, एषा बालतोषिणी च। ललितबोधिनी, बालतोषिणी, कालबोधिनी, कौशलबोधिनी,
सुन्दराणि नामानि न केवलं नामानि पुस्तकानि अपि सुन्दराणि तदपि सत्यमेव एतेषु पुस्तकेषु बालतोषिणीं ललितबोधिनीं च इदानीं क्रीणामि कालबोधिनीं कौशलबोधिनीं च अग्रे नेष्यति खलु भवती एव मम अभिप्रायम् उक्तवती अस्तु अत्र ध्वनिमुद्रिकाः अपि सन्ति किम् आम् सन्ति एतत् गेयसंस्कृतम् एतत् गीतसंस्कृतम् एतत् शिशुसंस्कृतम् एताः तिस्रः अपि ध्वनिमुद्रिकाः ददाति सान्द्रमुद्रिकाः इच्छति किम् इच्छामि किन्तु अग्रे नेष्यामि अस्तु देयकं सज्जीकरोमि परीक्षा समाप्ता वा आम भवत्याः आम मम अपि समाप्ता कथं लिखितवती भवती चिंता नास्ति उत्तीर्णता तु भवेत् भवती अहम अपि तथैव भवतु परीक्षा तु समाप्ता अद्य का योजना भवत्याः योजना का आदौ सम्यक् विश्रान्तिम् अनुभवामि पठनेन तथा श्रान्ता अस्ति वा भवती अथ किम् सप्ताहात् पठनमेव आसीत् खलु भवतु भवत्याः का योजना अद्य सायं पुरभवने नाटकम् अस्ति द्रष्टुं गच्छामि इति चिन्तयामि किं नाटकं विधिपरीक्षा नामकम् अहो पुनः तत्रापि परीक्षा एव परीक्षा इति नामश्रवणमात्रेणैव बिभेति भवति किन्तु सा विद्यालयस्य परीक्षा नास्ति भोः नाटकं के अभिनयन्ति नटरङ्गस्य कलाविदः ते तु नितरां प्रसिद्धाः अतः एव खलु अहं तत्र गच्छामि भवती अपि मया सह आगमिष्यति किम् कस्मिन् समये नाटकस्य आरम्भः षट्वादने इदानीं तु द्विवादनं तर्हि विश्रान्तिनिमित्तं समयोऽपि लभ्यते भवतु सायं गच्छाव तथैव भवतु अहं सायं सार्धपञ्चवादने भवत्याः गृहम् आगच्छामि तथैव भवतु सायं मिलाव अस्तु मिलाव Thank you.